बद्धविलोचनं मुनिवरन्नाथं शठद्वेषणं सेनेशं श्रियमिन्दिरा सहचरं नारायणं समुश्रये यद्वद्रीति राजां त्रिसर्वगैं कर्गजारिणं मङ्गीशवंशसम्भूतं राघवार्यमहं भजे रहिशिङ्करार्यमहं भजे नृसिंहार्यमहं भजे भरदार्यमहं भजे ताताचार्यमहं भजे नवकषाय खण्डाम्बरं त्रिदण्डपरिमण्डितं त्रिविधसत्त्वनिर्वाहकं दयाञ्जितदृगञ्जलं दरिदवादिवाग्वैभवं शमादिगुणसागरं शरणमे विरामानुजं हरिः ॐ वाङ् मे मनसि प्रतिष्ठिता मनो मे वाचि प्रतिष्ठितमाविराविर्महे धिवेदस्य माणिस्थः श्रुतं मे मा प्रहासीरनेनाधीतेनाहोरात्रान् सन्दधामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारमवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रश्यं वरुणः शन्नो भवत्परिहवा शन्ध इन्द्रो बृहस्पतिः शन्धो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ सहनावं पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः ॐ आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यां मा ब्रह्म निराकरोत् निराकरणमस्तु अनिराकरणं मेऽस्तु तदात्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु ॐ शान्ति शान्ति शान्तिः ॐ नमो ब्रह्मणे नमो अस्त्वनमो नमो ब्रह्मणे धारणं मे अस्त्वनिराकरणं धारयिता भूया सङ्कर्णयो श्रुतम् अथ श्री भगवद्रामानुज विरचितं शारीरकमीमांसा भाष्यं श्रीमते रामानुजाय नमः। अखिल भुवन जन्मस्थे मभंगादिलीले विनत विविध भूत व्रात रक्षैक दीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् शेमुखी भक्तिरूपा पाराशर्यवचस्सुधामुपनिषद्दुग्धाब्धिमध्योद्धृतां संसाराग्नि विदीपनव्यपगतप्राणात्मसञ्जीविनीं पूर्वाचार्यसुरक्षितां बहुमतिव्याघातदूरस्थितां आनीतान् तु निजाक्षरैः सुमनसो भौमाः पिबन्त्वन्वहम्। ब्रह्मसूत्राणि उपनिषत् एवं श्रीमद्भगवद्गीता इति वेदान्तदर्शने प्रस्थानत्रयत्वेन रूपेण प्रसिद्धम्। वेदान्तदर्शनस्य प्रस्थानं येभिः त्रिभिः भवति इति कृत्वा प्रस्थानत्रयम् इत्युच्यते।
यद्यपि वेदांत शब्देन वेदस्य अंतभागः नाम उपनिषत् इत्येव निगद्यते। वेदस्य अंतभागे वेदस्य सारभूतः योयम् अर्थः परमपुरुषस्वरूपरूपः सः अभिधीयते। अतएव तत्कृते उपनिषत् इत्यपि नाम उपसमीपे निषीदति निःशेषेण तिष्ठति पूर्णरूपेण गुरोः सन्निधौ आचार्यस्य सन्निधौ अध्यापकस्य प्राध्यापकस्य उपदेष्टुः सन्निधौ अवस्थाय पूर्णरूपेण स्थित्वा यत् तत्त्वं साक्षात् करोति तदेव उपनिषत् तदेव वेदान्ततत्त्वम्। तदर्थमेव गुरुकुलवासविशेषः अपि अपेक्षितः। तादृशस्य तत्त्वस्य स्थानत्रयं प्रकृष्टं स्थानं प्रस्थानं एका उपनिषत् द्वितीयं ब्रह्मसूत्रं तृतीयं श्रीमद्भगवद्गीता। यद्यपि वेदस्य अंतभागे उपनिषदि एव वेदस्य सारभूतः परमपुरुषतत्त्वविशेषः तदीयस्वरूपगुणविभूत्यादयः सर्वोऽपि उपपादितः उपपादिते तस्मिन् विषये यत्र क्वापि विरोधः विप्रतिपत्तिः अप्रतिपत्तिः अथवा अन्यथा प्रतिपत्तिः यदि जागर्ति तर्हि तत्तादृशस्थलेषु समाधानं यच्छति सन्देहपरिहारादिकं करोति सुष्ठु ज्ञानम् अवापयितुं संपूर्णं यत्नं करोति ब्रह्मसूत्रम्। अतः तद् द्वितीयं स्थानं प्रकृष्टं स्थानं ब्रह्मतत्त्व उपपादने। तृतीयं तत्तादृशस्य परब्रह्मतत्त्वस्य प्रवर्तकं वेदान्ततत्त्वस्य प्रवर्तकं तृतीयम् उत्कृष्टं स्थानं श्रीमद्भगवद्गीता। अतः इदं त्रयं प्रस्थानत्रयम् इति प्रसिद्धम्। एतत् प्रस्थानत्रयद्वारा एव वेदान्तोदितः तत्त्वविशेषः आविष्कृतो भूत्वा प्रवर्तितो भूत्वा उपासकानां कृते परमपुरुषसाक्षात्कारे उपकरोति। अतः वेदस्य अन्तभूत उपनिषदध्ययनानन्तरं उपनिषदर्थतत्त्वस्य सम्यक् साक्षात्कर्तुं ब्रह्मसूत्राणां श्रीमद्भगवद्गीतायाश्च अध्ययनम् अनिवार्यरूपेण कार्यं भवति। ब्रह्मसूत्राणि च साक्षात् परमपुरुषस्य विष्णोः एव अपर अवतारभूतेन व्यासेन महर्षिणा अनुगृहीतः। योऽयं व्यासः वेदस्य परिपूर्णस्य अध्ययनं विधाय वेदस्यैव व्यासरूपेण विस्तारम् एकस्य तस्य अपरिमितस्य वेदस्य वेदचतुष्टयरूपेण शाखा प्रशाखारूपेण च विभज्य अधिकर्तुं योग्यरूपेण अस्मत्कृते अनुग्रहं कृत्वा तदुपब्रह्मणरूपेण तादृश वेदस्य
अर्थतत्वस्य सम्यक् अधिगमन योग्यत्वेन रूपेण तदुपब्रह्मण भूतस्य अष्टादश पुराण समुदायस्यैव अनुग्रहम अकरोत्। अत्यंतं विस्तृतं विशिष्टं च एतत् सत्कार्यं वेदे निगदितस्य अर्थतत्वस्य सर्वस्यापि विस्तारार्थम्। उपनिषद अर्थतत्वस्य विस्तारः तत्र विद्यमान संदेहादीनां परिहारादिकं कथं भवेत्? तदर्थं ब्रह्मसूत्राणि। ब्रह्म परं ब्रह्म परं परमपुरुषतत्वं तदुद्बोधकं तत्स्वरूप रूप गुण विभूति उपासनादि प्रतिपादकं सूत्रमिदं ब्रह्मसूत्रम्। ब्रह्म अधिकृत्य उपपादितं सूत्रं ब्रह्मसूत्रम्। परमपुरुषः परं ब्रह्मैव अस्य सूत्रग्रन्थस्य विषयः। योयं वेदस्य अन्तभूत उपनिषदः विषयः स एव अत्रापि विषयः। तादृशमिदं ब्रह्मसूत्रम्। तस्य अनुग्रहमकरोत् अयमेव व्यासः महर्षिः। सम्यग्न्यायकलापेन महता भारतेन च उपब्रह्मितवेदाय नमो व्यासाय विष्णवे। वेदस्य उपब्रह्मणं योयम् अकरोत् व्यासः महर्षिः साक्षात् विष्णुरेव। विष्णोरेव अपरावतारोऽयं व्यासः। यतो हि विष्णुशब्दः अपि विषुर्व्याप्तौ इति धातुना समुत्पन्नः। व्याप्तिमेव अपरिमितां परमपुरुषस्य व्याप्तिम् उपपादयति। एवमेव व्यासः विस्तारः वेदार्थस्य विस्तारमकरोदयं पुराणोपपुराणादिना महाभारतवचनादिना च अर्थतत्वस्य विस्तारं योऽयमकरोत् सः व्यासः। सः न्यायकलापमकरोत् सम्यक् न्यायकलापेन सूत्रकलापेन। सूत्राणि ब्रह्मसूत्राणि तत्समूहः तस्य अनुग्रहम् अकरोत्। महाभारतं यत्र च लक्षशः श्लोकाः, तादृश उद्ग्रन्थे सर्वं सम्पूर्णं जगद्विस्तारमेव उपपाद्य अस्मत् कृते अनुग्रहम् अकरोत्। अत एव तेन विवरितुम् अनुपात्तं विषयविशेषमेव नास्ति। सर्वं व्यासस्यैव उच्छिष्टं, व्यासोच्छिष्टं जगत् सर्वं। महाभारते नास्ति इत्याकारकम् अर्थतत्त्वम् अन्यत्र कुत्रापि न भवति। यदिहास्ति तदन्यत्र, यन्नेहास्ति न तत् क्वचित्। अष्टादशपुराणवचनानामपि अर्थतत्त्वविस्तारः महाभारते वर्तते। वेदान्त अर्थतत्त्वादिकं वेदोक्त अर्थतत्त्वादीनामपि विस्तारादिकं तत्र मध्ये मध्ये पुङ्खानुपुङ्खरूपेण भगवान् व्यासः व्याकरोति। अतः यदि महाभारते किमपि नास्ति तर्हि अन्यत्र कुत्रापि जगति तले तद्वस्तुतत्त्वं भवितुमेव नार्हति। यदि जगतीतले किमपि वस्तुतत्त्वं वर्तते तत्सर्वं महाभारते
विवरीतमेव उपवर्णितमेव इति मन्तव्यम्। तत्तादृशोऽयं व्यासः महर्षिः तादृशस्य व्यासमहर्षेः ग्रन्थे उपवर्णितोऽयं विषयः। वेदान्तविषयः वेदस्य अर्थतत्त्वविस्ताररूपोऽयं विषयः। तद्धि ब्रह्मसूत्रं वेदान्त अर्थतत्त्वविस्तारकं सूत्रं तदपि सूत्ररूपेण सूक्ष्मरूपेण विद्यमानस्य विस्तृतस्य अर्थतत्त्वस्य उपपादनं करोति। तादृशस्य सूत्रस्य भाष्यम् अनुगृह्णन्ति विभिन्नाः आचार्याः, तन्मध्ये विशिष्टाद्वैतसिद्धान्तानुगुणं सविशेषाद्वैतसिद्धान्तानुगुणम् अर्थतत्त्वविस्तारम् अस्मत्कृते अनुगृह्णातुमुत्युक्ताः भगवत्पादरामानुजाचार्याः। ते तत्सूत्रव्याख्यानात् प्राक् भाष्य आरचनात् प्राक् आदौ एव मङ्गलाचरणं कुर्वन्ति, भगवन्तं सम्प्रार्थयन्ते मदीया शेमुषी भक्तिरूपा भक्तिरूपा शेमुषी भवतु श्रीनिवासे भवतु। परमपुरुषे एव मदीया शेमुषी भवतु, शुद्धा बुद्धिः मदीया परमपुरुषचरणनलिनग्रहणयोग्या एव सर्वदा भवतु इति प्रार्थनां कुर्वन्ति। ब्रह्मणि श्रीनिवासे मम भक्तिरूपा शेमुषी भवतु इति प्रधानं वाक्यम्। श्रीनिवासः श्रियः निवासः तस्मिन्नस्ति, यतो हि उरस्थधारः भगवान् रमेशः, उरसि एव तदीय हृदये एव सा रमा महालक्ष्मीः निवसति, अत एव अयं श्रीवत्सचिह्नः। तादृशः अयं श्रीनिवासः श्रीमन्नारायणः अर्चारूपेण तिरुमल मध्ये पर्वतप्रान्ते सप्तगिरौ दिव्यमङ्गलविग्रहविशिष्टवेषेण विराजमानः। तादृशे अर्चारूपि परब्रह्मणि श्रीनिवासे तिरुमल तिरुपत्यधिष्ठातृ देवे परमपुरुषे मम शेमुषी भवतु, शुद्धा बुद्धिः भवतु। शेहे मुष्णातीति शेमुषी, शेहे अन्धकारः, अन्धकारात् अस्माकं मोचनं करोति। शेहे मुष्णात् अन्धकारात् विमुक्तिमवापयति, तत्तादृशी बुद्धिः शुद्धा बुद्धिः परमपुरुषे भवतु, श्रीनिवासे भवतु, सापि भक्तिरूपा भवतु।
अविच्छिन्ना सन्ततस्मृतिरूपा भवतु इति वदति। सततं तस्यैव अनुसंधानं कर्तुं योग्यत्वेन रूपेण मदीया बुद्धिः संस्कारयुक्ता भवतु इति प्रार्थनां करोति। अनवरतं परमपुरुषस्य अनुध्यानं विना अन्यः मार्गः एव नास्ति। मोक्षस्य अत्यन्तम् उत्कृष्टः उत्तमः उपायः इति चेत् भक्तिः। ज्ञानेन मोक्षो भवति, परन्तु केवलेन ज्ञानेन न भवितुमर्हति, तत्तु शुष्कं भवति। अतः पुष्टेन ज्ञानेन, भक्त्या परिपुष्टेन ज्ञानेन मोक्षः। अतः भक्तिरपि पुष्टं ज्ञानमेकं परमपुरुषविषयकं सन्ततस्मृतिरूपं ज्ञानं तत् भक्तिशब्देन अभिधीयमानं। तादृशात् भक्तिरूपापन्नात् ज्ञानात् मोक्षः। अतः मदीया भक्तिरूपा शेमुषी परमपुरुषे भवतु इति सिद्धान्तस्य परमसिद्धान्तरूपेण विद्यमानस्य अर्थतत्त्वस्य आदौ मङ्गलपद्ये एव अस्मत्कृते प्रकाश्य उपपादयन्ति आचार्याः। न केवलं तावदेव, परमपुरुषः यद्यपि परव्यूहविभवान्तर्याम्यर्चारूपेण पञ्चधा पञ्चप्रकारेण अद्भुतरूपेण विराजमानः वर्तते, तथापि अर्चायां कलौ विद्यमानैः अस्मैभिः अस्माभिः अतिशायितप्रीतिः धर्तव्या। अतः अर्चामूर्तौ विशिष्टं एकं स्थानम् अस्माभिः सर्वैः अपि देयम् इत्याकारकम् अर्थतत्त्वमपि प्रकाशयति। यतोहि श्रीनिवासे मे भक्तिरूपा शेमुषी भवतु इति खलु भक्ति, अर्चास्वरूपेण विराजमान। यतोहि परः तत्र प्रसिद्धः, परमे व्योम्नि अक्षरे धाम्नि, व्यूहः सृष्टिसमये एव समायाति, विभवः तत्तदवतारकालः तदानीं ये आसन् तत्तादृशानां कृते एव दर्शनभाग्यविशेषो भवति। अन्तर्यामी तु ध्यानोपासनादिना एव साक्षात्कर्तुं योग्यः। तादृशध्यानोपानस उपासनादिकमपि अर्चाद्वारा एव सेत्स्यति। अन्तर्यामिस्वरूपरूपाद्यवगमनमपि अर्चास्वरूपविशेषे यदि सम्यग्गतिः वर्तते तदानीमेव साक्षात्कर्तुं शक्नोति। अतः कलौ अर्चायाः एव प्रामुख्यम्। तद्वारा एव अयं साकारं परमपुरुषम् अन्तर्यामिरूपेण विद्यमानमपि अवगत्य उपासनादिकं कर्तुं शक्नोति, अनुसन्धानादिकं कर्तुं शक्नोति। तत् परमपुरुषस्य निरन्तरध्यानोपासनादिकमपि कर्तुं शक्नोति। अतः अर्चायाः स्वरूपे विद्यमानं परमं प्राधान्यं यद्वर्तते तदस्मत्कृते अवगमयितुमिव। साकारे परे ब्रह्मणि एव अस्माकं रतिर्भवेत् इत्येतदपि स्पष्टयितुमेव
सिद्धांतोदितं अर्थं संग्रह्णाति इव आदौ एव उपपादयति हरे ब्रह्मणि श्रीनिवासे मम शेमुषी भक्ति रूपा शेमुषी भवतु निरंतरं भवतु तत्र निरंतर अनुध्यानेन विना भक्त्या परमपुरुषस्य अनुसंधानेन विना अन्यः मार्गः एव नास्ति अतः तदेव उपपादयति कीदृशः अयं श्रीनिवासः परम ब्रह्मस्वरूपेण विद्यमानः श्रीनिवासः किंच श्रुति शिरसि विदीप्तः श्रुति ही वेदः वेदस्य शिरः वेदान्तः उपनिषत् तत्र उपनिषदि विदीप्तः विशेषेण दीप्तः प्रकाशमानः वेदान्तेषु प्रकृष्ट प्रकाशरूपेण तदीय स्वरूप रूप गुण विभूत्यादिकं सर्वमपि उपपादितं भवति अतः तत्रैव प्रकाशमानः यावत्पर्यन्तं वेदस्य अंतभागे उपनिषत्सु अस्माकं संबंधः अध्ययनादिद्वारा न भवति तावत्पर्यन्तं तस्य परमपुरुषस्य पूर्णपुरुषोत्तमस्य स्वरूप रूप विभवादिकं विभूत्यादिकं किमपि अवगन्तुमेव न शक्नुमः तदीयं स्वरूप रूप गुण विशिष्टादि रूपेण विशिष्ट वेषेण तदुपासनादिकमपि अनुसंधानादिकमपि कर्तुं न शक्नुमः अतः अयं श्रुति शिरसि विदीप्तः परमपुरुषः परम ब्रह्म श्रीनिवासः वेदान्ते योऽयं विदितः परमपुरुषः परव्यूहादिरूपेण स एव अयम् अर्चायामपि श्रीनिवासरूपेण विराजमानः अतः अर्चास्वरूपे परस्वरूपापेक्षया भेदः अपि नास्ति स एव अयम् अयमेव सः सोऽपि पूर्णः अयमपि पूर्णः अन्तर्यामिस्वरूपरूपेण विराजमानः अपि पूर्णः एव अतः अयं पूर्णपुरुषोत्तमः तत्तादृशः अयं श्रुतिशिरसि विदीप्तः पुनः कीदृशः विनतविविधभूतव्रातरक्षैकदीक्षे दीक्षा अयं दीक्षामुपादाय वर्तते अयं दीक्षः नाम दीक्षितः दीक्षा अस्मिन्नस्तीति दीक्षः कस्मिन् परमपुरुषे परे ब्रह्मणि श्रीनिवासे श्रीनिवासः दीक्षः दीक्षामुपादाय विराजते का दीक्षा रक्षैकदीक्षा एका दीक्षा एकदीक्षः एकः एका दीक्षा का सा रक्षारूपा दीक्षा अतः रक्षैकदीक्षः एका दीक्षा यस्य सः एकदीक्षः रक्षा एव एका दीक्षा रक्षैकदीक्षा समेषां सर्वेषां संसारे विद्यमानानां सर्वेषां भूतव्रातं व्रातशब्दः समुदायपरः भूतशब्दः पञ्चभूतपर्यायः सर्वेऽपि पदार्थाः पाञ्चभौतिकाः अतः भूतव्रातस्य पाञ्चभौतिकसमुदायस्यापि सर्वस्य पूर्णरूपेण सर्वस्यापि इत्यर्थः विविधभूतव्रातस्य
प्राणी रूपेण भूत विशेषो अस्ति, मनुष्य रूपेण भूत विशेषो अस्ति, कृमि कीट जंतु सरीसृपादि रूपेण अपि भूतानि वर्तन्ते, पांच भौतिक तत्वानि वर्तन्ते, तेषां सर्वेषां अपि रक्षामेव दीक्षा रूपेण विदाय रूपेण उपादाय विराजते अयम श्रीनिवासः। सर्वान् अपि आकारयति, आगच्छन् तत्र, अहम् भवतां सर्वेषां परिरक्षणं करोमि। भवतां सर्वेषां इति चेत् सर्वेषां, केवलं जनानामेव इति न, प्रजानामेव इति न, प्रजासम्बन्धे विद्यमानानां च सर्वेषां प्राणिजातानां वस्तुजातानामपि परिरक्षणं कर्तुमेव उद्युक्तः, दीक्षामुपादाय विराजमानः इत्यर्थः। दीक्षा इति चेत् व्रती इत्यर्थः, दीक्षितः इति चेत् व्रती इत्यर्थः। दीक्षा शब्दः व्रतपर्याय, परिरक्षणमेव व्रतं यस्य इत्यर्थः। तादृशः अयं श्रीनिवासः अर्चास्वरूपेण विराजमानः। संसारे विद्यमानाः वयम् अपारक्लेशादिभिः संवलितास्सन्तः, तत्परिहारार्थं सर्वदा याचन्तः एव अत्र तत्र अन्यत्र सर्वत्रापि अटामः। अटमानानां च समेषां सर्वेषां कृते योऽयं रक्षणभारमुपादाय विराजमानः तत्तादृशः अयं श्रीनिवासः श्रुतिशिरसि विदीप्तः। केषां रक्षणं करोति? ये परं शरणागताः तेषां खलु, ये परं शरणमागच्छन्ति तेषां, ये परं प्रार्थयन्तः परमपुरुषस्य सन्निधिं येष्यन्ति, तेषां सर्वेषामपि परिरक्षणं करोति। विनत विविधभूतव्रातं विशेषेण नताः विनताः, नताः शरणागताः, नतिः शरणागतिः, प्रणामः इत्यर्थः, समर्पितः इत्यर्थः। ये परं समर्पिताः तेषां सर्वेषामेव रक्षणभारमेव व्रतरूपेण उपादाय विराजमानः अयं श्रियासहितः निवासः श्रीनिवासः। सर्वत्रापि वसति अयं, वसतीति वासः, सर्वत्रापि अन्तर्यामिरूपेण वसति, तत्तादृशः अयं श्रीनिवासः। तत्र तदीये चरणनलिनयोः मम भक्तिरूपाशेमुषी भवतु। पुनः कीदृशः अयं श्रीनिवासः तदपि उपवर्णयति। अखिलभुवनजन्मस्थेमभङ्गादिलीले अयं लीलः, तस्मिन् लीले लीला अस्मिन्नस्तीति लीलः। लीला नाम क्रीडा। क्रीडा कदा भवति? यदा मोदः आमोदः प्रमोदः तदानीमेव क्रीडा भवति। यदा जब जोश में है तब खेलते हैं। सर्वदा अयं परमपुरुषः निरन्तरं मोद प्रमोदेनैव भवति। अतः सार्वकालिकरूपेण अयं क्रीडः एव भवति। का क्रीडा अस्य? किं कन्दुकक्रीडा अथवा जलक्रीडा अथवा अन्यत् किमपि क्रीडाविशेषरूपेण विद्यमानः इति चेत् तद्भक्ति। भङ्गादिलीलः, भङ्गो नाम नाश, आदिशब्दः वर्तते भङ्गादिलीलः इति।
किम किम अस्ति अन्यत् इति चेत् स्थेम भंगादि रीदः स्थेम स्थिति ही इत्यर्थः यथा अस्ति तथैव परिरक्षणम् तत् स्थितिः लयः नाम नाशः तदेव भंगः इत्युच्यते सृष्टिः एव अत्र जन्म इत्युक्तं जन्म नाम उत्पत्तिः उत्पत्तिः स्थितिः लयः जन्म स्थेम भंगा इत्यर्थः जन्मस्थेम भंगाः एव उत्पत्ति स्थिति लयाः एव क्रीडायस्य सः जन्मस्थेम भंगादि लीलः लीला नाम क्रीडा लीलायस्य क्रीडायस्य सः इत्यर्थः कस्य स्थिति उत्पत्ति स्थिति लयादिकं करोति एकस्य शिशोः उत्पत्ति स्थिति लयादिकं वयमपि कुर्मः अतः वक्ति भुवनस्यैव अंडकोटि ब्रह्मांड समी सहितस्य अस्य भूमंडलस्य मंडलस्य भुवनस्य एव उत्पत्ति स्थिति लयादिकं यः लीलया करोति सः लीलया रिज तत्र आयासः एव न भवति मोदः आनन्दः प्रमोदः रिजत् आयासस्य का प्रसक्ति अतः तत्तादृशः अयं लीलः समस्तस्य अखिलस्य सर्वस्य निखिल इत्यपि वक्तुं शक्येत तन्नोक्तम् अखिल इति निखिल इत्युच्यते चेत् यद्यपि सर्वं विद्याकारक अर्थः भवति परन्तु नीर् इत्येवं रूपेण उपसर्गः निषेधार्थक उपदेय उपसर्गः तत्र आयाति अतः तन्मास्तु इति कृत्वा अखिल इत्युक्तम् अखिल इत्यत्र अयिति ब्रह्मणो नाम इत्युक्तत्वात् साक्षात् अकारेण आरम्भः अकारः इत्याकारकः यत् एकम् अक्षरम् अस्ति वर्तते तदेव विष्णुवाचकः अयिति ब्रह्मणो नाम इत्युक्तत्वात् अतः अखिल भुवनजन्म इत्युक्तम् न तु निखिल भुवनजन्म इति तादृशः समस्त तस्य अंडकोटि ब्रह्मांडस्य उत्पत्ति स्थिति लयादिकं यः क्रीडारूपेण करोति लीलया करोति तत्तादृशः अयं परमपुरुषः परम ब्रह्म पूर्ण पुरुषोत्तमः श्रीनिवासः श्रीमन्नारायणः योऽयं तिरुपतौ अर्चारूपेण विराजते तत्तादृशस्य तस्य परमपुरुषस्य परब्रह्मदत्तस्य चरणनलिनयुगाश्रयणम् तत्रैव निरन्तरा प्रीतिः अतिशायितभक्तिः प्रीतिः निरन्तरं भवेत् तादृशभक्तिः मम शेमुषी भक्तिरूपा शेमुषी मम भवतु इति आदौ एव आचार्याः प्रार्थनां कुर्वन्ति अखिलभुवनजन्मस्थेमभङ्गादिलीले विनतविविधभूतव्रातरक्षैकदीक्षे श्रुतिशिरसि विदीप्ते ब्रह्मणि श्रीनिवासे भवतु मम परस्मिन् शेमुषी भक्तिरूपा एवं मङ्गलपद्यस्य प्रथमस्य सरल अर्थविश्लेषणम् अग्रे तु श्वः अग्रिमं पद्यम् आलोकयामः।
Thank you.